జీవన వికాసానికి శ్రీ రామకృష్ణ ప్రభ యూట్యూబ్ ఛానల్ను చూడండి, సబ్స్క్రైబ్ చేసుకోండి. ఆబాల గోపాలాన్ని అలరించే శ్రీ రామకృష్ణ ప్రభ మాసపత్రికను చదవండి, చదివించండి. Sanjaya
विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगै जीवितेन वा येषामर्थे काञ्चितं नो राज्यं भोगसुखानि च अय्येव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यपितरः पुत्रः तथैव च पितामहः मातुलः श्वशुरा पौत्राः शालासम्बन्धिनस्तथा एतान् हन्तुमिच्छामि यतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु महीकृते विहत्य दातराष्ट्रान्नः का प्रीतिश्च जनार्दन पापमेव श्रयेदस्मात् अद्वैतानाथतायिनः तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं मत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोकोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यते जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽपि भवत्युथा अधर्मोऽपि भवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेया जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे धन्युः तन्मे क्षेमकरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्घे रथोपस्थमुपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः एवमुक्त्वार्जुनः सङ्घे रथोपस्थमुपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषाद